श्री महाविष्णु स्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदानाम् उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जया कोपार दैत्यारे सुरकार्य समर्पक अमृताप्ते करेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धार कृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृक्तांगं तस्मै श्रीहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं संचलयामाश तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामाश पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभु दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तुदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं वक्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयिं भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भस्मिनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः
सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान्नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम्। नाशयामि न सन्देहश्चात्र कार्योऽर्णुरेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम्। श्रीलक्ष्मीनारायण कवचम्। श्रीभैरवोवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसां पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणान् देश्य किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितो यं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। पूर्णेन्दुवदनं पीत वसनं कमलासनं। लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसो नेत्रेवता लक्ष्मी गोविन्दो जगदां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकाण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः। आं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं हसो लक्ष्मी नृसिंहक। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं ब्रं लं वं पातु जङ्घे हसो लक्ष्मी गदाधरः। सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। गं ङं ङं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु
नैऋत्यां निरतिश्य मां वरुणो पश्चिमेऽव्यान्मां वायव्येवतु मामरुत् उत्तरे धनदः पायात् ऐशान्यामीशरुवतु वज्रशक्ति दण्डखड्ग पाशयष्टि ध्वजाङ्किता सशूला सर्वदा पान्तु दिगीशा परमार्थदा अनन्तः पात्वद्धो नित्यम् ऊर्ध्वे ब्रह्मावताश्यमां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभु प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात् सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्रसौं ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौरिरिपुतः पायस्य मां केशवः ह्रीं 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 हा हा हसौ हस हसौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायाद्दन्तो विभुः श्रीं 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 सशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वरप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचेनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् कुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी स्वर्गागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न ददातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे
10 योजन विस्तीर्णा महाक्षेत्र वसुंधरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारे पापहारी नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदां च प्रकीर्तितं शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्वद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्तु दृश्यते एकत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविन्द
महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदानाम् उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जया कोपार दैत्यारे सुरकार्य समर्पक अमृताप्ते करेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धार कृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृक्ताङ्गं तस्मै श्रीहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामाश तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसि श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषा उञ्जहार महाविभुः धर्मं संस्थापयामाश पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभु दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तुदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं वक्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयिं भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भस्मिनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनानृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽर्णुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम्।
श्रीलक्ष्मीनारायण कवचम्। श्रीभैरवोवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणान् देश्य किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगदां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकाण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं हसो लक्ष्मी नृसिंहक ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं ब्रं ब्लं वं पातु जङ्घे हसो लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् गं ङं ङं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणो पश्चिमेऽव्यान्मां वायव्येवतु मामरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टि ध्वजाङ्किता सशूला सर्वदा पान्तु दिगीशा परमार्थदा अनन्तः पात्वद्धो नित्यम् ऊर्ध्वे ब्रह्मावताश्यमां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभु प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः
दामोदरोऽवतात् सायं निषादो नरसिंहकौ संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसंकटे ॐ ह्रीं ह्रसौं ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौरिरिपुतः पायस्य मां केशवः ह्रीं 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 हा हा हसौ हस हसौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायाद्दन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वरप्रदं लक्ष्मीसंवदनं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् कुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी स्वर्गागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न ददातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारि पापहारी नमोऽस्तुते
अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्यसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्वद्वारेण संकीर्ण पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्तु दृश्यते एकत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णुरमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविन्द महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे वेदानाम् उद्धाराधाररूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकोपार दैत्यारे सुरकार्यसमर्पक अमृताप्ते करेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योग
कूलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृक्ताङ्गं तस्मै श्रीहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चालयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभु। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्तार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तुदयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ। भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं वक्तु देवाः परमदुर्लभं। ददामि परमप्रीतः स्तवस्यास प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः। मयिं भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा। नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसा। न रोगा वातिकाः पैताः श्लेष्मसम्भस्मिनस्तथा। नाकालमरणं तस्य कदापि च भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम्। नाशयामि न सन्देहश्चात्र कार्योऽर्णुरेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम्। श्रीलक्ष्मीनारायणकवचम्। श्रीभैरवोवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं। रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण
ब्रह्मालोकपितामह ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणान् देश्य किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकाण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ व्रीं व्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं हसो लक्ष्मी नृसिंहक ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं ब्रं ब्लं वं पातु जङ्घे हसो लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् गं ङं ङं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणो पश्चिमे व्यान्मां वायव्येवतु मामरुत् उत्तरे धनदः पायात् ऐशान्यामीशरोवतु वज्रशक्तिदण्डखड्ग पाशयष्टि ध्वजाङ्किता सशूला सर्वदा पान्तु दिगीशा परमार्थदा अनन्तः पात्वद्धो नित्यम् ऊर्ध्वे ब्रह्मावताश्यमां दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभु प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात् सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्रसौं ह्रीं श्रीं मूलं लक्ष्मी नारायणोऽवतु ॐ ॐ ॐ रणराजचौरिरिपुतः पायस्य मां केशवः ह्रीं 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 ह ह हसौ हस हसौ
वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायाद्दन्तो विभुः श्रीं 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 सशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वरप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचेनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् कुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजेत्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं धात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन नः सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी स्वर्गागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न ददातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीशालिग्रामस्तोत्रम् ॐ अस्य श्री शालिग्रामस्तोत्रमन्त्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः श्री शालिग्रामस्तोत्रमन्त्र जपे विनियोगः युधिष्ठिरुवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारी पापहारी नमोस्तुते अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तूयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालयुत्शुद्धं तत्तूयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि
वाचपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायुतकोटिपुण्यां खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। सालग्रामशिला यत्र यत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्यसम्भवं शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातरे यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वराहं वामनं तथा। पीत्रवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदा कूर्म शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्वद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्तु दृश्यते।